अथ एकोनचत्वारिंशः सर्गः। विश्वामित्रवच श्रुत्वा कथान्ते रघुनन्दनः उवाच परमप्रीतो मुनिम् दीप्तमिवानलम्। श्रोतुमिच्छामि भद्रम् ते, विस्तरेण कथामिमाम्। पूर्वजो मे कथम् ब्रह्मन् यज्ञम् वै समुपाहरत्। तस्य तद्वचनम् श्रुत्वा कौतूहलसमन्वितः विश्वामित्रस्तु काकुत्स्थ मुवाच प्रहसन्निव। श्रूयताम् विस्तरो राम सगरस्य महात्मना, शङ्करश्वशुरो नाम्ना हिमवानिति विश्रुतः। विन्ध्यपर्वतमासाद्य निरीक्षेते परस्परम्, तयोर्मध्ये समवद् यज्ञः स पुरुषोत्तमः। स हि देशो नरव्याघ्र प्रशस्तो यज्ञकर्मणि, तस्यास्वचर्याम् काकुत्स्थ दृढधन्वा महारथः। अंशुमानकरोत्तात सगरस्य मते स्थितः, तस्य पर्वणितम् यज्ञम् यजमानस्य बासवः। राक्षसीम् तनुमास्थाय यज्ञयाश्वमपाहरत्। ह्रियमाणे तु काकुत्स्थ तस्मिन्नश्वे महात्मनः। उपाध्यायगणाः सर्वे यजमानमथा ब्रुवन्, अयम् पर्वणि वेगेन यज्ञयाश्वोपनीयते। हर्तारम् जहि काकुत्स्थ हयश्चैवोपनीयताम्। यज्ञच्छिद्रम् भवत्येतत् सर्वेषामशिवायनः। तत्तथा क्रियताम् राजन् यज्ञोच्छिद्रः कृतो भवेत्। सोपाध्यायवच श्रुत्वा तस्मिन् सदसि पार्थिवः। षष्ठिम् पुत्रसहस्राणि वाक्यमेतदुवाचः, गतिम् पुत्रा न पश्यामि रक्षसाम् पुरुषर्षभाः। मन्त्रपूतैर्महाभागै रास्थितोऽपि महाक्रतुः, तद्गच्छत विचिन्वध्वम् पुत्रका भद्रमस्तु वः। समुद्रमालिनीम् सर्वाम् पृथिवीमनुगच्छथ, एकैकम् योजनम् पुत्रा विस्तारमभिगच्छथ। यावत्तुरगसन्दर्शः स्तावत्खनतमेदिनीम्, तमेव हयहर्तारम् मार्गमाणा ममाज्ञया। दीक्षितः पौत्रसहितः सोपाध्यायगणस्त्वहम्, इह स्थास्यामि भद्रम् भो यावत्तुरगदर्शनम्। ते सर्वे हृष्टमनशो राजपुत्रा महाबलाः, जग्मुर्महीतलम् राम पितुर्वचनयन्त्रिताः। गत्वा तु पृथिवीम् सर्वा मदृष्ट्वा तम् महाबलाः। योजनायामविस्तार मेकैको धरणीतलम्, विविदुः पुरुषव्याघ्रा वज्रस्पर्शसमैर्भुजैः। शूलैरशनिकल्पैश्च हलैश्चापि सुदारुणैः, विद्यमाना वसुमती ननादरघुनन्दन। नागानाम् बध्यमानानाम् असुराणाम् च राघव, राक्षसानाम् दुराधर्षम् सत्त्वानाम् निनदो भवतु। योजनानाम् सहस्राणि षष्ठिम् तु रघुनन्दन, विभिदुर्धरणीम् राम रसातलमनुत्तमम्। एवम् पर्वतसंवादम् जम्बूद्वीपम् नृपात्मजाः, खनन्तो नृपशार्दूल सर्वतः परिचक्रमुः। ततो देवाः सगन्धर्वाः स
सासुराः सहपन्नगाः सम्भ्रान्तमनसः सर्वे पितामहमुपागमन् ते प्रसाद्य महात्मानम् विषण्णवदनास्तदा ऊचुः परमसन्त्रस्ताः पितामह मिदम् वचः भगवन् पृथिवी सर्वा खन्यते सगरात्मजैः बहवश्च महात्मानो बध्यन्ते जलचारिणः अयम् यज्ञहरोऽस्माक मनेनाश्वोपनीयते इति ते सर्वभूतानि हिंसन्ति सगरात्मजाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकोनचत्वारिंशः सर्गः